ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वस्वरूपाय दुर्गात्मिकाय श्री जगदम्बा दुर्गादेवी नमः। ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वस्वरूपाय दुर्गात्मिकाय श्री जगदम्बा दुर्गादेवी नमः। ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वस्वरूपाय दुर्गात्मिकाय श्री जगदम्बा दुर्गा। अथ तन्त्रोक्तं देवी सूक्तम्। ॐ महादेव्य महा ॐ नमो नमो देव्य महादेव्ये शिवाय सततं नमः। नमो प्रकृते भद्राय नियता प्रताय स्मृताहं रुद्राय नमो नित्याय गौरी धात्रे नमो नमः। ज्योतिषनाय चन्द्ररूपेण सुखाय सततं नमः। कः कल्याणे प्रयतां विद्धे सिद्धे कुर्मो नमो नमः। नैष्यते भ्रूभृतां लक्ष्मी सवारणे ते नमो नमः। दुर्गाय दुर्गपराय सराय सर्वकारिणे ख्याताय तथे कृष्णाय धूम्राय सततं नमः। अतिसोमरात्रिः रुद्राय नमस्ताय नमो नमः। नमो जगत्प्रतिष्ठाय देव्यो कृते नमो नमः। या देवी सर्वभूतेषु विष्णुमयति शब्दिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु विष्णुमयति शब्दिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु चेतनभिधीयते नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु चेतनभिधीयते नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु तृष्णिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु कृपारूपेण संस्थिता। नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु मुक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमो। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता। नमस्तस्यै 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 नमो नमो। इन्द्राणीं धिष्ठार्थे भूतानां चाखिलेषु या भूतेषु सततं तस्य व्याप्तिदेव्यो नमो नमः। चित्तिरूपेण या कृता समेतः व्याप्तो स्थिता जगतः। नमस्तस्यै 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 नमो नमो। स्तुतां सुरः पूर्वाभीष्टानां श्रान्तां सुरेन्द्रदिनेषु सेवितां करोतु स नः शुभेहेतेश्वरी शुभानिं भद्रायन्ति च पदं। याशं वहदं चोद्यतः दैत्यः ता पीतास्मः शिरां च सुरेः नमस्तस्यै। या च स्मृतं तक्षमीडा च मे हन्ति नः सर्वदा पदो भक्तिः विनयः हरमुक्तिभिः। ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपाय त्रिगुणात्मिकाय श्री जगदम्बा दुर्गा देवी नमः। ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपाय त्रिगुणात्मिकाय श्री जगदम्बा दुर्गा देवी नमः। ॐ दुर्गा दुर्गा आरती समनी दुर्गा पद निवारणी दुर्गम च छेदनी दुर्गसाधनी दुर्गनाशनी दुर्गतो दुदारिणी दुर्गनिहंत्री दुर्गमाफा दुर्गम ज्ञानदा दुर्गदैत्रोगमाला दुर्गमा दुर्गमालोका दुर्गमात्म स्वरूपिणी दुर्गमा प्रदा दुर्गम विद्या दुर्गम महाश्रुता दुर्गम ज्ञान संसना दुर्गम ध्यान भाषणी दुर्गमहा दुर्गमंगा दुर्गमार्थ स्वरूपिणी दुर्गमा सुखसंहंत्री दुर्गमाई दुधारिणी दुर्गमंगड़ी दुर्गमता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गा दुर्गदारिणी। ओम श्री दुर्ग महाकाली महालक्ष्मी महासरस्वती स्वरूपाय त्रिगुणात्मिकाय श्री जगदम्बा दुर्गा देवी षष्ठांगं ब्राह्मण समर्पयामि। ओम श्री।